केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। मंगलादि श्लोकाः इति प्रथमपाठस्य द्वितीय बिन्दोः पंचमं पद्यं भवति। परिष्कुर्वन्त्वर्थान् सहृदयधुरीणाः कतिपये तथापि क्लेशो मे कथमपि गतार्थो न भविता। तिनीन्द्राः संक्षोभं विदधतु पयोधेः पुनरिमे किमेतेनायासो भवति विफलो मन्दरगिरेः इति। अस्य पद्यस्य अन्वयः एवं भवति। कतिपये सहृदयधुरीणाः अर्थान् परिष्कुर्वन्तु तथापि मे क्लेशः कथमपि गतार्थो न भविता। इमे तिमीन्द्राः पुनः पयोधेः संक्षोभं विदधतु एतेन मन्दरगिरेः आयासः किं विफलो भवति इति। अत्र अलङ्कारशास्त्रे अन्ये अनेके ग्रन्थाः रचिताः सन्ति, विरच्यन्ते च। एवम् अनेकेषु अलङ्कारशास्त्रग्रन्थेषु मध्ये रसगङ्गाधरोऽपि अन्यतमः स्यात्। तेन रसगङ्गाधरस्य वैशिष्ट्यं किम्? इतरग्रन्थाः इव एषः रसगङ्गाधरः अपि अन्यतमः इति सामान्यग्रन्थाः इत्येव जानीयुः इति चेत् तथा न। रसगङ्गाधरः विलक्षणः ग्रन्थः। अस्य ग्रन्थस्य महत्त्वं वर्तते, वैशिष्ट्यं वर्तते इति अस्मिन् पद्ये जगन्नाथः प्रतिपादयति। कथम् इति चेत् कतिपये सहृदयधुरीणाः अर्थान् परिष्कुर्वन्तु इत्युक्ते केचन सहृदयश्रेष्ठाः आलङ्कारिकाः साहित्यशास्त्रस्य अर्थान् स्वबुद्ध्यनुसारं विचारयन्तु नाम। तेषां विचारेण विवेचनेन मम एतस्य ग्रन्थस्य निर्माणप्रयासः विफलः न भवति। तथापि मे क्लेशः कथमपि गतार्थो न भविता। तत्र एकं दृष्टान्तं ददाति। इमे तिमीन्द्राः पुनः पयोधेः संक्षोभं विदधतु एतेन मन्दरगिरेः आयासः किं विफलो भवति इति। महामत्स्याः क्षीरसमुद्रे पुनः पुनः समुद्रस्य संक्षोभं कुर्वन्तु नाम, किन्तु मन्दरपर्वतस्य यः मथनप्रयासः वर्तते स च विफलो न भवति। इत्युक्ते तादृशप्रयासः मदीयः अलङ्कारशास्त्रसम्बद्धः रसगङ्गाधर निर्माणरूपः विफलो न भवति इत्याशयं रसगङ्गाधरस्य वैशिष्ट्यम् अत्र अस्ति इति पद्येन प्रकाशितवान् जगन्नाथः। अनन्तरं षष्ठं पद्यं भवति। निर्मायनूतनमुदाहरणानुरूपं काव्यं मयात्र निहितं न परस्य किञ्चित् किं सेव्यते सुमनसां मनसापि गन्धः कस्तूरिका जननशक्तिभृता मृगेण। अस्य पद्यस्य अन्वयः इत्थं वक्तव्यो भवति। उदाहरणानुरूपं नूतनं काव्यं निर्माय मया अत्र परस्य किञ्चिदपि न निहितं। कस्तूरिका जननशक्तिभृता मृगेण सुमनसां गन्धः
मनसापि सेव्यते किम् इति। अस्मिन् पद्ये सः रसगंगाधरस्य एकं वैशिष्ट्यं पुनः प्रतिपादयति। अत्र लक्ष्यत्वेन यानि यानि उदाहरणानि दर्शितानि वर्तन्ते रसगंगाधरे तानि सर्वाण्यपि उदाहरणानि मया नूतनतया इव निर्मितानि, अन्येषां कवीनां काव्येभ्यः न स्वीकृतानि इति अस्य रसगंगाधरस्य एतद् वैशिष्ट्यम् अत्र प्रतिपादयति। उदाहरणानुरूपं नूतनं काव्यं निर्माय मया अत्र परस्य किञ्चिदपि न निहितम् इति। तत्र एकं दृष्टान्तमपि उपस्थापयति। कस्तूरिका जननशक्तिभृता मृगेण सुमनसां गन्धः मनसापि सेव्यते किम्। कस्तूरिका जननशक्तिभृता मृगेण, कस्तूरी गन्धम् उत्पादयितुं समर्थो भवति कस्तूरी मृगः। तादृशः मृगः किं पुष्पगन्धं सेवते वा? न सेवते खलु। अतः तादृश काव्यनिर्माण सामर्थ्यवता मया अन्येषां काव्यानि उदाहरणत्वेन कुतः स्वीकर्तव्यानि? मयैव प्रतिभा पूर्णेन नूतन काव्यमेव निर्माय रसगंगाधरे लक्ष्यत्वेन उदाहृतं वर्तते इति अनेन पद्येन निरूपितवान्। अनन्तरं षष्ठं पद्यमिदं सम्पन्नं। सप्तमं पद्यं भवति। मननतरितीर्ण विद्यार्णवो जगन्नाथ पंडित नरेन्द्रः रसगंगाधर नाम्नीं करोति कुतुकेन काव्यमीमांसाम्। मननतरितीर्ण विद्यार्णवः जगन्नाथ पंडित नरेन्द्रः इमां रसगंगाधर नाम्नीं काव्यमीमांसां कुतुकेन करोति इति अस्य पद्यस्य अन्वयः। मननतरितीर्ण विद्यार्णवः इत्युक्ते मननरूपा तरिः नौका इत्यर्थः। मननरूप नौकया विद्यासमुद्रं तीर्णः। एवं मननतरितीर्ण विद्यार्णवः, मननतर्या तीर्णः विद्यार्णवः येन तादृशः जगन्नाथ पंडित नरेन्द्रः, जगन्नाथ पंडिताख्यः मनुष्यश्रेष्ठः लीलया रसगंगाधर नामकं काव्यविचारग्रन्थं करोति इति। अन्तिमं पद्यं भवति। रसगंगाधर नामा सन्दर्भोऽयं चिरं जयतु किंचकुलानि कवीनां निसर्गसम्यञ्चि रञ्जयतु। एषः रसगंगाधर नाम सन्दर्भः, सन्दर्भो नाम ग्रन्थः, चिरं जयतु बहुकालं सर्वोत्कर्षेण वर्तताम्। किंच निसर्गसम्यञ्चि कवीनां कुलानि रञ्जयतु। स्वभावतः समीचीनानि कवीनां कुलानि रञ्जयतु, तोषयतु, आनन्दयतु इति स्वाशयम् अस्मिन् पद्ये प्रकटितवान्। इत्थं मंगलाचरणपूर्वकं विद्यागुरोः वन्दनं, रसगंगाधरस्य वैशिष्ट्यञ्च पूर्वोक्तेषु पद्येषु प्रतिपादितम् आचार्येण जगन्नाथेन। इदानीं भवान्
मूलग्रन्थस्यापि अभ्यासं कुर्यात्। रसगंगाधरे मूलग्रन्थे एतानि पद्यानि लिखितानि सन्ति। पाठसामग्र्यामपि मूलग्रन्थः दत्तो वर्तते। भवान् स्पष्ट उच्चारणपूर्वकं तं मूलग्रन्थं पठेत्। अहम् एकवारम् एतानि पद्यानि वदामि, भवान् सम्यक् शृणोतु। स्मृतापि तरुणातपं करुणया हरन्ति नृणामभङ्गुरतनुत्विषां वलयिता शतैर्विद्युताम् कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। श्रीमज्ज्ञानेन्द्रभिक्षोरधिगतसकलब्रह्मविद्याप्रपञ्चः काणादीराक्षपादीरपि गहनगिरो यो महेन्द्रादवेदीत्। देवादेवाध्यगीष्टस्मरहरनगरे शासनं जैमिनीयम् शेषाङ्कप्राप्तशेषामलभणितिरभूत् सर्वविद्याधरो यः पाषाणादपि पीयूषं स्यन्दते यस्य लीलया तं वन्दे पेरुभट्टाख्यं लक्ष्मीकान्तं महागुरुं। निमग्नेन क्लेशैर्मननजलधेरन्तरुदरं मयोन्नीतो लोके ललितरसगङ्गाधरमणिः हरन्नन्तर्ध्वान्तं हृदयमधिरूढो गुणवताम्। अलङ्कारान् सर्वानपि गलितगर्वान् रचयतु परिष्कुर्वन्त्वर्थान् सहृदयधुरीणाः कतिपये। तथापि क्लेशो मे कथमपि गतार्थो न भविता। तिनीन्द्राः संक्षोभं विदधतु पयोधेः पुनरिमे। किमेतेनायासो भवति विफलो मन्दरगिरेः। निर्मायनूतनमुदाहरणानुरूपं काव्यं मयात्र निहितं न परस्य किञ्चित्। किं सेव्यते सुमनसां मनसापि गन्धः कस्तूरिका जननशक्तिभृता मृगेण। मननतरितीर्णविद्यार्णवो जगन्नाथपण्डितनरेन्द्रः रसगङ्गाधरनाम्नीं करोति कुतुकेन काव्यमीमांसाम्। रसगङ्गाधरनामा सन्दर्भोऽयं चिरं जयतु किञ्चकुलानि कवीनां निसर्गसम्यञ्चिरञ्जयतु। ततः परं रसगङ्गाधरे मूलपङ्क्तिः एवं वर्तते। तत्र कीर्ति परमाह्लाद गुरुराजदेवता प्रसादाद्यनेक प्रयोजनकस्य काव्यस्य व्युत्पत्तेः कविसहृदययोः आवश्यकतया गुणालङ्कारादिभिर्निरूपणीये तस्मिन् विशेष्यतावच्छेदकम् तदितरभेदबुद्धौ साधनं च तल्लक्षणं तावन्निरूप्यते इति। अत्र ग्रन्थकारः पंडितराजो जगन्नाथः काव्यस्य प्रयोजनमपि निर्दिशति। किं काव्यस्य प्रयोजनं जगन्नाथेन उक्तम् इति चेत् कीर्ति परमाह्लाद गुरुराज देवता प्रसादादि अनेक प्रयोजनकस्य काव्यस्य इति सः उक्तवान्। तर्हि काव्यस्य प्रयोजनं जगन्नाथमते कीर्तिः नाम यशः, परमाह्लादः इत्युक्ते आनन्दः, गुरुराजदेवता प्रसादः इत्युक्ते गुरोः राज्ञः देवतायाः प्रसादः अनुग्रहः। एतादृशप्रयोजनानि काव्यस्य भवन्ति इति जगन्नाथस्य आशयः। काव्यप्रकाशकारः मम्मटभट्टः अपि काव्यस्य प्रयोजनम् उक्तवान्।
काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंमिततयोपदेशयुजे इति। काव्यं यशसे कीर्तये अर्थकृते अर्थप्राप्तये व्यवहारविदे व्यवहारज्ञानाय शिवेतरक्षतये अमङ्गलनाशाय सद्यः परनिर्वृतये पठनसमनन्तरं दर्शनसमनन्तरं वा अलौकिकानन्दप्राप्तये कान्तासंमिततया उपदेशयुजे कान्तोपदेश सदृशोपदेशयोगाय कान्तोपदेश तुल्य उपदेश प्राप्तये इत्येवं रूपेण षट् प्रयोजनानि मम्मटाचार्येण उक्तानि। तानि प्रयोजनानि एव संक्षिप्ततया कीर्ति परमाह्लाद गुरुराजदेवता प्रसादाद्यनेकप्रयोजनकस्य इत्यनेन अत्र पंडितराज जगन्नाथेनापि उक्तानि इति अवगन्तव्यं भवति। तत्र काव्यं यशसे इत्युक्तम् अत्र कीर्तिपदेन तत् निर्दिष्टम्। अत्र सद्यः परनिर्वृतये इति काव्यप्रकाशे उक्तम्, अत्र परमाह्लाद इति पदेन तदुक्तम्। गुरुराजदेवता प्रसाद इति तु शिवेतरक्षतये इति यदुक्तं तत् गुरुराजदेवता प्रसादपदेन तदुक्तं भवति। आदिपदेन व्यवहार ज्ञानम् अमङ्गलनाशः उपदेशः च स्वीकर्तव्यो भवति। इत्थं पंडितराज जगन्नाथेन अत्र काव्यप्रयोजनम् अपि निर्दिष्टं भवति। काव्यस्य अनेके विषयाः भवन्ति। गुणः, अलङ्कारः, रीतिः, दोषः, काव्यभेदाः इत्येते विषयाः प्रतिपादनीयाः भवन्ति। तर्हि तेषु विषयेषु सत्सु प्रथमं काव्यस्य लक्षणं किम् इति ज्ञातव्यं भवति। ततः परं तादृशकाव्ये के विषयाः भवन्ति इति ज्ञातुं शक्यन्ते। इत्यतः आदौ काव्यस्य लक्षणं प्रतिपादयति जगन्नाथः। तत् काव्यलक्षणम् अग्रिमध्वनिमुद्रायां निरूप्यते। सुकृति जनहृति परिलसित शुभ वरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित का